श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमः सर्वेभ्यः। अस्माकं प्रदत्तकार्यं वर्तते यत् ईशावास्योपनिषदः कञ्चन श्लोकं चित्वा भाष्यत्रये नाम द्वैते अद्वैते विशिष्टाद्वैते च व्याख्यानं किं श्लोकानाम् इति प्रदत्तकार्यं। मया चितः श्लोकः तु 14तमः श्लोकः। इदानीं भाष्यत्रये व्याख्यानं किम् इति पश्यामः। आदौ श्लोकं सम्भूतिं च विनाशं च यस्तद्वेदोभयं सह विनाशेन मृत्युं तीर्त्वा सम्भूत्या अमृतमश्नुते इति श्लोकः। आदौ अद्वैतमते व्याख्यानं किम् इति पश्यामः। सम्भूतिः अत्र अद्वैते अकारस्य लोपः जातः इति उक्तम्, अतः असम्भूतिः इति स्वीकर्तव्यं भवति। असम्भूतिः नाम अविद्या इति। विनाशं नाम हिरण्यगर्भः। अत्र किमर्थम् इत्युक्ते धर्मधर्मी अभेदात् विनाशः हिरण्यगर्भः इति अत्र अद्वैते स्वीकृतं वर्तते। पुनः मृत्युः इत्युक्ते अनैश्वर्यादि मृत्युः अथवा अधर्म कामादिदोषजातं मृत्युः इति। अमृतं नाम प्रकृतेः दया अथवा प्रकृतिलयलक्षणम् इति अद्वैतमते। तर्हि आहत्य श्लोकस्य अर्थः कः इत्युक्ते हिरण्यगर्भस्य उपासनेन अणिमादि ऐश्वर्यं प्राप्य अनैश्वर्यादि नाम अधर्म कामादि दोषजातं मृत्युं तीर्त्वा असम्भूत्यायाः नाम अविद्यायाः उपासनया अमृतं नाम प्रकृतेः दया प्राप्नोति इत्यर्थः अद्वैतमते। यदि वयं विशिष्टाद्वैतमते पश्यामः चेत् अत्र सम्भूतिः नाम समाधिरूप परब्रह्मानुभूतिः एव सम्भूतिः। अत्र असम्भूतिः नास्ति, सम्भूतिः एव। विनाशम् इत्युक्ते योगविरोधिनां वर्जनम् इति विनाशं। मृत्युः नाम समाधिविरोधिपापम् इति मृत्युः। अमृतम् इत्युक्ते परब्रह्म प्राप्तम् इति अमृतं विशिष्टाद्वैतमते। तर्हि आहत्य श्लोकस्य अर्थः कः इत्युक्ते यः समाधिरूप परब्रह्मानुभूतिं योगविरोधिनां वर्जनं च अंग अंगीभावेन यः जानाति सः समाधिविरोधि रूपपापं मृत्युं तीर्त्वा समाधिविरोधिरूपपापमेव मृत्युः अत्र। अतः समाधिविरोधिरूपपापं मृत्युं तीर्त्वा परब्रह्मप्राप्तिरूपं मोक्षं, परब्रह्मप्राप्तिः एव मोक्षमिति, अतः परब्रह्मप्राप्तिरूपमोक्षं प्राप्नोति इत्यर्थः विशिष्टाद्वैतमते। तर्हि द्वैते पश्यामः चेत् सम्भूतिः नाम हरिः सृष्टिकर्ता इत्यस्य ज्ञानम् एव सम्भूतिः। विनाशं नाम हरिः न केवलं सृष्टिकर्ता अपि च संहारकर्ता इत्यस्य ज्ञानं विनाशम्। मृत्युः नाम दुःखः अत्र। अमृतम् इत्युक्ते आनन्दः। सो अतः मोक्षे अत्र द्वैते मोक्षभागद्वयं वर्तते। आदौ दुःखनिवृत्तिः अनन्तरम् आनन्दप्राप्तिः च। तर्हि हरिः सृष्टिकर्ता इति ज्ञानात् आनन्दप्राप्तिः भवति, सः एव संहारकर्ता इति ज्ञानात् दुःखनिवृत्तिः भवति इत्यर्थः द्वैतमते। एवं भाष्यत्रये विवरणं दत्तं वर्तते अस्य श्लोकस्य। धन्यवादाः।